द्वात्रिंशत् सर्गः हनुमन् मन्त्रः। अङ्गदस्य वच श्रुत्वा सुग्रीवः सचिवैः सह लक्ष्मणं कुपितं श्रुत्वा मुमोचासनमात्मवान् सचिवान् अब्रवीद् वाक्यं निश्चित्य गुरुलाघवं मन्त्रज्ञान् मन्त्रकुशलः मन्त्रेषु परिनिष्ठितान् न मे दुर्व्याहृतं किञ्चित् नापि मे दुरनुष्ठितं लक्ष्मणो राघव भ्राता क्रुद्ध किमिति चिन्तये असुहृद्भिर्ममामित्रैः नित्यमन्तरदर्शिभिः मम दोषान् सम्भूतान् श्रावितो राघवानुजः अत्र तावद्यथा बुद्धिः सर्वैरेव यथाविधि भावस्य निश्चयस्तावत् विज्ञेयो निपुणं शनैः न खल्वस्ति मम त्रासः लक्ष्मणान्नाभिराघवात् मित्रं त्वस्थानकुपितं जनयत्येव सम्भ्रमं सर्वथा सुकरं मित्रं दुष्करं परिपालनम् अनित्यत्वात्तु चित्तानां प्रीतिरल्पेऽपि भिद्यते अतो निमित्तं त्रस्तोऽहं रामेण तु महात्मना यन्ममोपकृतं शक्यं प्रतिकर्तुं न तन्मया सुग्रीवेणैव मुक्तस्तु हनुमान् मारुतात्मजः उवाच स्वेन तर्केण मध्ये वानरमन्त्रिणां सर्वथा नैतदाश्चर्यम् यस्त्वं हरिगणेश्वर न विस्मरसि सुस्निग्धम् उपकारकृतं शुभम् राघवेण तु वीरेण भयमुत्सृज्य दूरतः त्वत्प्रियार्थं हतो वाली शक्रतुल्यपराक्रमः सर्वथा प्रणयात् क्रुद्धः राघवो नात्र संशयः भ्रातरं संप्रहितवान् लक्ष्मणं लक्ष्मीवर्धनम् त्वं प्रमत्तो न जानीषे कालं कालविदाम्बर फुल्लसप्तच्छदश्यामा प्रवृत्ता तु शरच्छिवा निर्मलग्रहनक्षत्राः द्यौप्रणष्टवलाहका प्रसन्नाश्च दिशः सर्वाः सरितश्च सरांसि च प्राप्तमुद्योगकालं तु नावैषि हरिपुङ्गव त्वं प्रमत्त इति व्यक्तं लक्ष्मणोऽयमिहागतः आर्तस्य हृतदारस्य परुषं परुषान्तरात् वचनं वर्षणीयं ते राघवस्य महात्मनः कृतापराधस्य हिते नान्यत् पश्याम्यहं क्षमम् अन्तरेणाञ्जलिं बद्ध्वा लक्ष्मणस्य प्रसादनात् नियुक्तैर्मन्त्रिभिर्वाच्यः ह्यवश्यं पार्थिवो हितम् अत एव भयं त्यक्त्वा ब्रवीम्यवधृतं वचः अभिक्रुद्धसमर्थो हि चापमुद्यम्य राघवः सदेवासुरगन्धर्वं वशे स्थापयितुं जगत् न सक्षमः कोपयितुं यप्रसाद्य पुनर्भवेत् पूर्वोपकारं स्मरता कृतज्ञेन विशेषतः तस्य मूर्ध्ना प्रणम्य त्वं सपुत्रः सुहृज्जनः राजंस्तिष्ठ स्वसमये भर्तुर्भार्येव तद्वशे न राम रामानुजशासनं त्वया कपीन्द्रयुक्तं मनसाप्यबोहितुं मनोहिते ज्ञास्यति मानुषं बलं स राघवस्यास्य सुरेन्द्रवर्चसः। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे हनुमन्मन्त्रो नाम द्वात्रिंशत् सर्गः।